अथ विष्णु सहस्रनाम स्तोत्रम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः सान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्यापेतं नारायण। स्तुवन्तः तं तमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। ओ धर्मः सर्वधर्माणां भवतः परमो मतः। किं च तन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभन्देव देवमनन्तं पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्फुरन्नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्फुरन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महद्भूतं सर्वभूतमहोद्भवम्। एष मे सर्वधर्माणां परमोऽधिकतमो मतः। यद्भक्तः पुण्डरीकाक्षं स्तवैरर्चेतरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः। परमय्यो महद्ब्रह्मा परमय्यः परायणः। पवित्राणां पवित्रयो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां यो विलपिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्यश्च प्रलययाति पुनरेव विवक्षे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णुर्नाम सहस्रं मे शृणुतामभयामहम्। यानि नामानि गौराणि विख्यातानि महात्मनः। ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विश्वं विश्वकारो भूतभव्यभवत्प्रभो। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्येता प्रधानपुरुषेश्वरः। नरसिंहो श्रीमान् केशवः पुरुषोत्तमः। सर्वश्रेष्ठस्थाणुर्भूतादिर्निरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अनेयो ऋषिकेशः पद्मनाभो वरप्रभुः। विश्वकर्मा मनुस्पष्टस्थविष्टस्थविरो ध्रुवः। कृष्णो लोहिताक्षः प्रचोदनः। प्रभूतस्त्रिक्तमुग्धानं पवित्रं मङ्गलं परम्। ईशानः प्राणजः प्राणो ज्येष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमे धन्ये मेधावी विक्रमक्रमः। अनुत्तमो दुरादर्शः कृतज्ञः किरिरात्मवा। सुरेशः शरणं सर्वाधीश्वरेतः प्रजाभवः। महासंवत्सरो व्याधः प्रत्ययः सर्वदर्शनः। सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिलक्षितः। वृषापविरभेयात्मा सर्वयोनिनिष्कृतः। सर्वसमनः सत्यः समात्मा संविदः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रभो शिरा
प्रकाशात्मप्रतापनः वेदस्पृष्टाक्षरो मन्त्रश्चासु भास्करदुर्भिः नमो भानुशशबिन्दुसुरेश्वरः औषधं जगतस्य दुःसत्यधर्मा पराक्रमः भूतभव्यवमन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः योगादिविद्योगावर्गो नैकमायो महाशनः अदृश्यो गत्तरूपश्च सहस्रविदनन्तदिनः इष्टो शिष्टशिष्टेष्टः शिखण्डी नहुषोऽपिशः क्रोधः क्रोधवित्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निरधिष्ठानामप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्गणेश्वरः अनुकूलश्च तावतः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभित् महन्नित्योरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् सविदित्ययः अक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् विकासनः भवक्षोभणो देवः श्रीगर्भपरमेश्वरः वर्णं कारणं कर्ता विकर्ता गहनो गुरः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्भ्रुवः परिनिधिं परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविरुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षरः मृगः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थानस्थावरस्थानः प्रमाणं बीजमव्ययम् अर्थो रथो महाकोशो महाभोगो महाधनः निर्विण्णस्थभिष्ठो भूर्धर्मभूयुगमहामहः नक्षत्रदेविर्नक्षत्री क्षमक्षामः समीहनः यज्ञमहेयस्य प्रगस्सन्त्रं सदाङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वयज्ञो ज्ञानमुत्तमम् सुव्रतसुमुखः सूक्ष्मः सुघोषः सुमहः सुहृत् मनोहरोदितक्रोधा वीरबाहुर्विदारुणः मनस्समशो व्यापी नैकात्मानेककर्मके वत्सरो वत्सरो वत्सी रत्नगर्भोधनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः नमस्तिरे विसत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभिद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमभोमृतमः सोमः पुरुषत्तमः विनयोदयः सत्यसन्धो दाशार्हासर्वापतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः ब्रह्मो निधनतात्मा मोहादविषयोन्तकः अहमजो महानः स्वाभाव्योदिता मित्रप्रमोदनः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः महावराहो गोविन्दश्रुषेण गणकाङ्गदी वेधास्वाङ्गोजितः कृष्णोदितः सङ्कर्षणोच्युतः भगवान् भगहानन्दी वनमाली हलायुधः भन्वाखण्डपरशुरुदारुणो द्रविणप्रदः सामगः सामा निर्वाणं शुभाङ्गशान्तिः स्रष्टा कुमुदः कुवलेशयः मणिवर्ती निवृत्तात्मा सङ्केताक्षेम गच्छिवः श्रीवत्सवासः
श्रीपतिः श्रीमताम्बरः श्रीकश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः सक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चन्द्रसंशयः उदीर्णः सर्वतश्चक्षुरुणीशश्वाश्वास्वतस्थिरः भूयो भूषणो भूतिर्विशोकः शोकनाशनः रचिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः प्रकीर्तः प्रद्युम्नो विदविक्रमः कालने विनिहावेन शौरिशूरजनेश्वरः लोकात्मा लोके च केशवः केशिवा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्दिश्य पुरविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महायज्ञा महायज्ञो महाहविः स्तोभ्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजमस्तीर्थकरो सुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो युधिष्ठिरः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु विलयो नलः दर्पः दर्पदो दृप्तो दर्दरो नभापरितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सनातनः एकोनैकस्वाकाकी यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णार्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विश्वमस्वाद्यावृता क्षीरतरश्चलः मायिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेघदो धन्यः सत्यमेधाधराधरः तेजो विशोद्विधिधरः सर्वशस्त्रभृताङ्गः विग्रहो विग्रो मेघशृङ्गो गदाग्रदः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्देवविदेवता समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दरावासो दुरारिः गृहाङ्गो लोकसारङ्गस्तु तन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः बुद्धः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसरशृङ्गे यज्ञः सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुन्दः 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 पर्जन्यः पावनोदितः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुमृतः सिद्धः शत्रुजिच्छत्रुदापनः यत्रो गोतुम्बरो सत्यश्रावणरात्रित्रिशूदनः सहस्रार्चिः सप्तदिव्यः सप्तैधाः सप्तवाहनः किरणगोनित्यो हयत्कृद्वेनाशनः मनुर्विकृशः स्थूलो गुणभिर्निर्गुणो महान् अमृतस्वधृतस्वास्यः प्राक्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीतः सर्वकामदः आश्रमश्रमणः क्षामस्तु कर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितातमः अपराजितः सर्वतः विद्याविनो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुद्भुगविभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुक्भोक्ता सुखदोणैकजोऽग्रजः निर्विण्णः सदा महर्षि लोकाधिष्ठानमुद्भवः सनातनतमः कपिलः कपिलत्ययः स्वस्ति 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 दक्षिणः रौद्रः कुण्डलीचक्रे विक्रम्यूर्तिप्रशासनः साविवः शब्दतः शिशिरः सर्वशीतलः अक्रूरः पेशलो दत्तो दक्षिणक्षमिणावरः दत्तमो विनयः पुण्यश्रवणकीर्तिनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
प्रथितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः वीरात्मा गिरिशोऽद्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीस्तु वीरो रुचिराङ्गदः आधारिनिलयो धाता पुष्पः सम्प्रजागरः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वविदेकात्मा जन्ममृत्युजरादिवः भूर्भुवस्वस्तरुस्तारस्तपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृतियज्ञी यज्ञभुगि यज्ञसाधनः यज्ञान्तर्यज्ञमन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः एवमेतन्नः स्पृष्टा विशेषः पापनाशनः षण्डभिन्नन्तरी चक्रे शारङ्गधन्वा गदाधरः सर्वप्रहरणायुध ॐ नम इति सङ्कीर्तनीयस्य केशवस्य महात्मनः यदिदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् वेदान्तगो ब्राह्मणस्याक्षत्रियो विजयी भवेत् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् दुर्गान्यतितरत्याशो पुरुषः पुरुषोत्तमः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः न वासुदेवभक्तानामशुभौ विद्यते क्वचित् स्तवमधीयानश्रद्धा भक्तिसमन्वितः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः यौः सदण्डाकनक्षत्राखण्डिशो भूर्महोदधिः ससुरासुरगन्धर्वौ स्वयक्षोरगराक्षसम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः सर्वागमानामाचारः प्रथमं परिकल्पते पितरो देवा महाभूतानि धातवः योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्मचा एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां सिद्ध्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं श्रीयर्षितार्पणमस्तु हरिः ओं तत्सत् हरिः ओं तत्सत्
हरि ओम तत्सत्